श्रीशैलपुत्री स्तोत्रम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरां मूलाधारिस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं सर्वमङ्गलमाङ्गल्यां सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गसस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम्। आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरां मूलाधारिस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं सर्वमङ्गलमाङ्गल्यां सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गसस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम्। आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं
पूर्णेन्दुनिभां गौरां मूलाधारिस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं सर्वमङ्गलमाङ्गल्यां सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गशस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम्। आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरां मूलाधारिस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं सर्वमङ्गलमाङ्गल्यां सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गशस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम्। आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरां मूलाधारिस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं
चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं सर्वमङ्गलमाङ्गल्यां सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गसस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम्। आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरां मूलाधारस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं सर्वमङ्गलमाङ्गल्यां सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गसस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम्। आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरां मूलाधारस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं
सर्वमङ्गलमाङ्गल्यं सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गसस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम्। आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरां मूलाधारस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं सर्वमङ्गलमाङ्गल्यं सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गसस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम्। आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरां मूलाधारस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं सर्वमङ्गलमाङ्गल्यं सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं
शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गसस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम्। आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरां मूलाधारस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं सर्वमङ्गलमाङ्गल्यां सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गसस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम्। आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरां मूलाधारस्थितां शिवां पाटम्बरपरिधानां रत्नकिरीटशोभितां त्रिनेत्रां शूलधारिणीं चन्द्रकोटिसमप्रभां कमलपुष्पहस्तां च भक्ताभीष्टफलप्रदां शैलराजसुतां देवीं शङ्करप्रियकारिणीं सर्वमङ्गलमाङ्गल्यां सर्वसिद्धिप्रदायिनीं नवदुर्गासु प्रथमां ब्रह्मचारिण्यपूर्वजां त्रैलोक्यपूजितां देवीं शैलपुत्रीं नमाम्यहम्। योगिनां हृदयस्थां च योगमायां सनातनीं योगविद्यां महाशक्तिं सर्वतत्त्वस्वरूपिणीं
भक्तानां दुःखनाशाय करुणामृतसागरां सर्वरोगहरां देवीं सर्वसौख्यप्रदायिनीं दुर्गां दुर्गतिनाशाय भक्तसागरपारिणीं भवबन्धविनाशाय मुक्तिदां परमेश्वरीं शिववामाङ्गसस्तां तां शान्तां सर्वार्थसाधिनीं भुक्तिमुक्तिप्रदां देवीं शैलपुत्रीं नमाम्यहम् आद्यां शक्तिं महादेवीं त्रिगुणात्मकरूपिणीं सृष्टिस्थितिलयकारीं सर्वकारणकारणां विद्यां बुद्धिप्रदां देवीं धनधान्यप्रदायिनीं पुत्रपौत्रप्रदां लक्ष्मीं सर्वस्मृतिदायिनीं कालरात्रिस्वरूपां तां महिषासुरमर्दिनीं शुम्भनिशुम्भसंहारां चण्डमुण्डविनाशिनीं भक्तवत्सलतां देवीं शरणागतपालिनीं सर्वाभीष्टप्रदां नित्यां शैलपुत्रीं नमाम्यहम्। ॐ देवी शैलपुत्रै